बहुयोजनविस्तीर्णो गभीरस्तावदेव हि बहुयोजनविस्तीर्णो गभीरस्तावदेव हि मणिद्वीपस्य परितो वर्तते तु सुधोदधिः बहुयोजनविस्तीर्णो गभीरस्तावदेव हि मणिद्वीपस्य परितो वर्तते तु सुधोदधिः बहुयोजनविस्तीर्णो गभीरस्तावदेव हि मणिद्वीपस्य परितो वर्तते तु सुधोदधिः मरुत्सङ्घट्टनोत्कीर्ण तरङ्गशतसङ्कुलः मरुत्सङ्घट्टनोत्कीर्ण तरङ्गशतसङ्कुलः रत्नाच्छवालुकायुक्तो झषशङ्खः समाकुलः रत्नाच्छवालुकायुक्तो झषशङ्खः समाकुलः मरुत्सङ्घट्टनोत्कीर्ण तरङ्गशतसङ्कुलः रत्नाच्छवालुकायुक्तो झषशङ्खः समाकुलः वीचिसङ्घर्षसञ्जात लहरीकणशीतलः वीचिसङ्घर्षसञ्जात लहरीकणशीतलः नानाध्वजसमायुक्त नानापोतगतागतैः वीचिसङ्घर्षसञ्जात लहरीकणशीतलः नानाध्वजसमायुक्त नानापोतगतागतैः विराजमानः परितः तीररत्नद्रुमो महान् विराजमानः परितः तीररत्नद्रुमो महान् तदुत्तरमयो धातुः निर्मितो गगनेतलः तदुत्तरमयो धातुः निर्मितो गगनेतलः विराजमानः परितः तीररत्नद्रुमो महान् तदुत्तरमयो धातुः निर्मितो गगनेतलः सप्तयोजनविस्तीर्णः प्राकारो वर्तते महान् सप्तयोजनविस्तीर्णः प्राकारो वर्तते महान् नानाशस्त्रप्रहरणा नानायुद्धविशारदाः नानाशस्त्रप्रहरणा नानायुद्धविशारदाः सप्तयोजनविस्तीर्णः प्राकारो वर्तते महान् नानाशस्त्रप्रहरणा नानायुद्धविशारदाः।